श्री शनि स्तोत्रम् कोणान्तकोरद्रयमूथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मृतो यो हरति च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुरा किं पुरुषोरगेन्द्र गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्र पशवो मृगेन्द्र वन्यास्य कीटपतङ्गभृङ्गा पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशास्य दुर्गाणि वनानि यत्र सेनानिवेशा पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्मासगुणान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यत्प्रदेशात् स्वगृहं प्रविष्टस्तदीयवारेश नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। सृष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरिषो हरति पिनाकी एकस्त्रिधारिक् यजुषाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। शन्यष्टकं यः प्रयतः प्रभाते नित्यां सुपुत्रै पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दश नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। श्रीराहुस्तोत्रम् शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहु सूर्यरिपुश्चैव विषजाली भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बले भुजगेशस्तीक्ष्णदष्टः क्रूरकर्माग्रहाधिपः। द्वादशैस्तानि नामानि नित्यं यो नियतः पठेत् जपत्वा तु प्रतिमां रय्यां शीर्षजामाससुस्थितां नीलैर्गन्धाक्षते पुष्पै भक्त्या सम्पूजयत्नतः विधिना वह्निमादाय दुर्वान्नाज्यान्हुतिः क्रमात् तन्मन्त्रेणैव जुह्याद्याौ दष्टोत्तरं सदं हुत्यैवं भक्तिमान् राहुं प्रार्थयेद्ग्रहनायकम् सर्वापद्विनिविद्यर्थं प्राञ्जलिः प्रणतो नरः। राहुकरालवदन रविचन्द्रभयङ्करः तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा। सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजिता सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय। कृपाणफलकाहस्ता त्रिशूलिन् वरदायक गरलातिगरालास्य
गदान्मे नाशयाखिलान् स्वरभानु सर्ववदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहु दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत् विषान्न जायते भीतिः महारोगस्य का कथा सर्वान् कामानमवाप्नोति नष्टं राज्यमवाप्नुयात् श्रीकेतुस्तोत्रम् मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्र विशारद सर्वरोगहरं ब्रूहि केतुः स्तोत्रमनुत्तमम् सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम् गुह्याद् गुह्यतमं केतुः ब्रह्मणा कीर्तितं पुरा आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षस्य चतुर्थो ज्ञानदायकः पंचमः कपिलाक्षस्य षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भस्य धूम्रवर्णोष्टमस्तथा नवमः कृत्तकण्ठस्य दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैस्ते महाक्रूरा सर्वोपद्रवकारका पर्वकाले पीडयन्ते दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रं केतुरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदते कुलुख्यधाने विलिखेत षट्कोणं मण्डलं शुभं पद्मदष्टदलं तत्र विलख्ये च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत् दानेनानेन सुप्रीतः केतुः स्यात्तस्य सौख्यदः वत्सरं प्रियता भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमा तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। श्रीनवग्रहस्तोत्रम् जपाकुसुमसङ्कासं कासप्येयं महाद्युतिं तमूरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधे शङ्खतुषाराभं शिरोर्दार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं धरणे गर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतां त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं
पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवेद्युः स्वप्ननाशरम् नरनारी नृपाणां च भवेद्युः स्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनम् ग्रहनक्षत्रजा पीडास्तस्कराग्निसमुद्भवा ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः। श्रीशनिस्तोत्रम् कोणान्तकरौद्रयमुथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरति च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुरा किं पुरुषोरगेन्द्र गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्र पशवो मृगेन्द्र वन्यास्य कीटपतङ्गभृङ्गा पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशा पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्मासगुणान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यत्प्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। सृष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरिषो हरति पिनाकी एकस्त्रिधारिक् यजुषाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। षण्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रै पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि दश नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। श्रीराहुस्तोत्रम् शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहु सूर्यरिपुश्चैव विषजाली भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बले भुजगेशस्तीक्ष्णदष्टः क्रूरकर्माग्रहाधिपः। द्वादशैस्तानि नामानि नित्यं यो नियतः पठेत् जपत्वा तु प्रतिमां रय्यां शीसजामाससु स्थितां नीलैर्गन्धाक्षते पुष्पै भक्त्या सम्पूजयत्नतः
विधिना वह्निमादाय दुर्वान्नाज्यान्हुतिः क्रमात् तन्मन्त्रेणैव जुह्याद्याव दष्टोत्तरं सदम् हुत्यैवं भक्तिमान् राहुं प्रार्थयेद्ग्रहनायकम् सर्वापद्विनिविद्यर्थं प्राञ्जलिः प्रणतो नरः राहुकरालवदन रविचन्द्रभयङ्करः तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहकासुत सूर्यारे सिद्धगन्धर्वपूजिता सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्ता त्रिशूलिन्वरदायक गरलातिगरालास्य गदान्मे नाशयाखिलान् स्वरभानु सर्ववदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहु दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत् विषान्न जायते भीतिः महारोगस्य का कथा सर्वान् कामानमवाप्नोति नष्टं राज्यमवाप्नुयात् श्रीकेतुस्तोत्रम् मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतोः स्तोत्रमनुत्तमम् सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम् गुह्याद्गुह्यतमं केतुः ब्रह्मणा कीर्तितं पुरा आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षस्य चतुर्थो ज्ञानदायकः पंचमः कपिलाक्षस्य षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भस्य धूम्रवर्णोष्टमस्तथा नवमः कृत्तकण्ठस्य दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैस्ते महाक्रूरा सर्वोपद्रवकारका पर्वकाले पीडयन्ते दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रं केतुरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदते कुलुख्यधाने विलिखेत षट्कोणं मण्डलं शुभं पद्मदष्टदलं तत्र विलख्ये च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत् दानेनानेन सुप्रीतः केतुः स्यात्तस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमा तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। श्रीनवग्रहस्तोत्रम् जपाकुसुमसङ्कासं कासप्पेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधे शङ्खतुषाराभं शिरूर्दार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं धरणे गर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं
सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतां त्रिलोकेशं तं नमामि बृहस्पतिं। हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति। नरनारी नृपाणां च भवेद्युः स्वप्ननाशनम्। नरनारी नृपाणां च भवेद्युः स्वप्ननाशनम्। ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनम्। ग्रहनक्षत्रजा पीडास्तस्कराग्निसमुद्भवा ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः। श्रीशनिस्तोत्रम्। कोणान्तकरौद्रयमुथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरति च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुरा किं पुरुषोरगेन्द्र गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्र पशवो मृगेन्द्र वन्यास्य कीटपतङ्गभृङ्गा पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशा पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्मासगुणान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यत्प्रदेशात् स्वगृहं प्रविष्टस्तदीयवारेश नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। सृष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरति पिनाकी एकस्त्रिधारिक् यजुषाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। षण्यष्टकं यः प्रयतः प्रभाते नित्यां सुपुत्रै पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कौणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दश नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। श्रीराहुस्तोत्रम्। शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं
सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः राहु सूर्यरिपुश्चैव विषजाली भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बले भुजगेशस्तीक्ष्णदष्टः क्रूरकर्माग्रहाधिपः द्वादशैस्तानि नामानि नित्यं यो नियतः पठेत् जपत्वा तु प्रतिमां रय्यां शीर्षजामाससुस्थितां नीलैर्गन्धाक्षते पुष्पैः भक्त्या सम्पूजयत्नतः विधिना वह्निमादाय दुर्वान्नाज्यान्हुतिः क्रमात् तन्मन्त्रेणैव जुह्याद्याव दष्टोत्तरं सदं हुत्यैवं भक्तिमान् राहुं प्रार्थयेद्ग्रहनायकं सर्वापद्विनिविद्यर्थं प्राञ्जलिः प्रणतो नरः राहुकरालवदन रविचन्द्रभयङ्करः तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजिता सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्ता त्रिशूलिन्वरदायक गरलातिगरालास्य गदान्मे नाशयाखिलान् स्वरभानु सर्ववदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहु दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत् विषान्न जायते भीतिः महारोगस्य का कथा सर्वान् कामानमवाप्नोति नष्टं राज्यमवाप्नुयात् श्रीकेतुस्तोत्रम् मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतोः स्तोत्रमनुत्तमम् सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमं गुह्याद्गुह्यतमं केतुः ब्रह्मणा कीर्तितं पुरा आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षस्य चतुर्थो ज्ञानदायकः पंचमः कपिलाक्षस्य षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भस्य धूम्रवर्णोष्टमस्तथा नवमः कृत्तकण्ठस्य दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैस्ते महाक्रूरा सर्वोपद्रवकारका पर्वकाले पीडयन्ते दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रं केतुरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदते कुलुख्यधाने विलिखेत षट्कोणं मण्डलं शुभं पद्मदष्टदलं तत्र विलख्ये च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत् दानेनानेन सुप्रीतः केतुः स्यात्तस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः
मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमा तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। श्रीनवग्रहस्तोत्रम् जपाकुसुमसङ्काशं काशपेयं महाद्युतिं तमूरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधे शङ्खतुषाराभं शिरूर्दार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं धरणी गर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतां त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवेद्युः स्वप्ननाशनम् नरनारी नृपाणां च भवेद्युः स्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनम् ग्रहनक्षत्रजा पीडास्तस्कराग्निसमुद्भवा ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः। श्रीशनिस्तोत्रम् कोणान्तकरौद्रयमूथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरति च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराकिं पुरुषोरगेन्द्र गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्रा पशवो मृगेन्द्र वन्यास्य कीटपतङ्गभृङ्गा पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशास्य दुर्गाणि वनानि यत्र सेनानिवेशा पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्मासगुणान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यत्प्रदेशात् स्वगृहं प्रविष्टस्तदीयवारेश नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। सृष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरिषो हरति पिनाकी एकस्त्रिधारिक् यजुषाममूर्तिस्
तस्मै नमः श्रीरविनन्दनाय शन्यष्टकं यः प्रयतः प्रभाते नित्यां सुपुत्रै पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते कौणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि दश नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। श्रीराहुस्तोत्रम् शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहु सूर्यरिपुश्चैव विषजाली भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बले भुजगेशस्तीक्ष्णदष्टः क्रूरकर्माग्रहाधिपः द्वादशैस्तानि नामानि नित्यं योनियतः पठेत् जपत्वा तु प्रतिमां रय्यां शीर्षजामाससुस्थितां नीलैर्गन्धाक्षते पुष्पै भक्त्या सम्पूजयत्नतः विधिना वह्निमादाय दुर्वान्नाज्यान्हुतिः क्रमात् तन्मन्त्रेणैव जुह्याद्याव दष्टोत्तरं सदं हुत्वैवं भक्तिमान् राहुं प्रार्थयेद्ग्रहनायकम् सर्वापद्वीन् विद्यार्थं प्राञ्जलिः प्रणतो नरः राहुकरालवदन रविचन्द्रभयङ्करः तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजिता सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्ता त्रिशूलिन्वरदायक गरलातिगरालास्य गदान्मे नाशयाखिलान् स्वरभानु सर्ववदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहु दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत् विषान्न जायते भीतिः महारोगस्य का कथा सर्वान् कामानमवाप्नोति नष्टं राज्यमवाप्नुयात्। श्रीकेतुस्तोत्रम् मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतोः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम् गुह्याद्गुह्यतमं केतुः ब्रह्मणा कीर्तितं पुरा आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षस्य चतुर्थो ज्ञानदायकः पंचमः कपिलाक्षस्य षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भस्य धूम्रवर्णोष्टमस्तथा नवमः कृत्तकण्ठस्य दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैस्ते महाक्रूरा सर्वोपद्रवकारका पर्वकाले पीडयन्ते दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रं केतुरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदते कुलुख्यधाने विलिखेत षट्कोणं मण्डलं शुभं पद्मदष्टदलं तत्र विलख्ये च विधानतः
नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत् दानेनानेन सुप्रीतः केतुः स्यात्तस्य सौख्यदः वत्सरं प्रियता भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमा तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। श्रीनवग्रहस्तोत्रम् जबाकुसमसङ्कासं कासप्येयं महाद्युतिं तमूरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधे शङ्खतुषाराभं शिरूर्दार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं धरणी गर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतां त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवेद्युः स्वप्ननाशरं नरनारी नृपाणां च भवेद्युः स्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनं ग्रहनक्षत्रजा पीडास्तस्कराग्निसमुद्भवा ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः। श्रीशनिस्तोत्रम् कोणान्तकरौद्रयमुथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरति च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुरा किं पुरुषोरगेन्द्र गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्र पशवो मृगेन्द्र वन्यास्य कीटपतङ्गभृङ्गा पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशा पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्मासगुणान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च
तस्मै नमः श्रीरविनन्दनाय प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय अन्यत्प्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे शनरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय सृष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरिषु हरति पिनाकी एकस्त्रिधारिक् यजुषाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय शन्यष्टकं यः प्रयतः प्रभाते नित्यां सुपुत्रै पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते कौणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि दश नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। श्रीराहुस्तोत्रम् शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः राहु सूर्यरिपुश्चैव विषजाली भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बले भुजगेशस्तीक्ष्णदष्टः क्रूरकर्माग्रहाधिपः द्वादशैस्तानि नामानि नित्यं यो नियतः पठेत् जपत्वा तु प्रतिमां रय्यां शीसजामाससु स्थितां नीलैर्गन्धाक्षते पुष्पैः भक्त्या सम्पूजयत्नतः विधिना वह्निमादाय दुर्वान्नाज्यान्हुतिः क्रमात् तन्मन्त्रेणैव जुह्याद्यौ दष्टोत्तरं सदं हुत्यैवं भक्तिमान् राहुं प्रार्थयेद्ग्रहनायकं सर्वापद्विनिविद्यर्थं प्राञ्जलिः प्रणतो नरः राहुकरालवदन रविचन्द्रभयङ्करः तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजिता सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्ता त्रिशूलिन्वरदायक गरलातिगरालास्य गदान्मे नाशयाखिलान् स्वरभानु सर्ववदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहु दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत् विषान्न जायते भीतिः महारोगस्य का कथा सर्वान् कामानमवाप्नोति नष्टं राज्यमवाप्नुयात्। श्रीकेतुस्तोत्रम् मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतोः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम् गुह्याद्गुह्यतमं केतुः ब्रह्मणा कीर्तितं पुरा आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षस्य चतुर्थो ज्ञानदायकः पंचमः कपिलाक्षस्य षष्ठः कालाग्निसन्निभः
सप्तमो हिमगर्भस्य धूम्रवर्णोष्टमस्तथा नवमः कृत्तकण्ठस्य दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैस्ते महाक्रूरा सर्वोपद्रवकारका पर्वकाले पीडयन्ते दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रं केतुरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदते कुलुख्यधाने विलिखेत षट्कोणं मण्डलं शुभं पद्मदष्टदलं तत्र विलख्ये च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत् दानेनानेन सुप्रीतः केतुः स्यात्तस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमा तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। श्रीनवग्रहस्तोत्रम् जपाकुसुमसङ्कासं कासप्येयं महाद्युतिं तमूरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधे शङ्खतुषाराभं शिरूर्दार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं धरणे गर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतां त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवेद्युः स्वप्ननाशरम् नरनारी नृपाणां च भवेद्युः स्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनम् ग्रहनक्षत्रजा पीडास्तस्कराग्निसमुद्भवा ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः।